गणनान्त्वगणपतिगृह्वामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन् सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च mm हिरण्ययेन -hmm. स देवो याति भुवना विपश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रितो यञ यज्ञियम् भागमेतुरायस्पोषायजमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः आप्यायस्व समे तु ते विश्वतः सोम वृष्णियम् भव अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरेमिमायसलीलानि तक्षती एकपदी द्विपदि स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध् दिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरानिवेशनी यच्छ नः शर्म सप्रथा क्षेत्रस्य पतिना वयगुम् हिते नेव जयामसि गामश्वम् पोषयित्मास नो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च पुनः कण्वागस्त्वापितरम् युवानमन्वातागुम्स्येत्वयितम् तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधानिदधे पदम् समूढमस्य पागुम् सुरे विष्णो रराटमसि विष्णो पृष्ठमसि विष्णोऽस्न्यत्रे एस्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा अधिदेवता अधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हा अद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासुद्रमिनन्दे हि चित्रम् इन्द्रमरुत्व इह पाहि अपि तव प्रणीति तव शूरशर्मन्नाविभासन्ति कवयः सु यज्ञाः ब्रह्म प्रथमम् पुरस्ताद्विशीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च यो निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ mm. प्रवः शुक्राय भरद्वं भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति णीमासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु प्रजापते प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयेण यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तवहन्ते न राजन् हविषमादयस्व ओम् अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः mm. सखा कया, mm. कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमेदसनन्मातरम् पुनः mm. पितरन्त प्रयान्सुवः यत्ते देवे निरृतिरबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवताप्रत्यधिदेवतासहिताय राघवे नमः केतुम् केतवे, के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् महिषो मृगाणाम् ्येनो गृध्या नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् रयिम् पूर्ववीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते यू ओ प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः